श्रीगुरुदत्तात्रेयाय नमः ॐ दत्तात्रेयं महात्मानां वरदं भक्तवत्सलं प्रपन्नार्तिहरं वन्दे स्मतृगामी सनोवतु दीनबन्धुं कृपासिन्धुं सर्वकारणकारणम् सर्वरक्षाकरं वन्दे स्मतृगामी सनोवतु शरणागत दीनार्थपरित्राणपरायणम् नारायणं विभुं वन्दे स्मतृगामी सनोवतु सर्वानर्दहरं देवं सर्वमङ्गलमङ्गलम् सर्वक्लेशहरं वन्दे स्मतृगामी सनोवतु ब्रह्मण्यं धर्मतत्त्वग्नं भक्तिकीर्तिविवर्धनम् भक्ताभीष्टप्रदं वन्दे स्मतृगामी सनोवतु शोषणं पापपङ्कस्य दीपनं ज्ञानतेजसः च पापप्रशमनं वन्दे स्मतृगामी सनोवतु सर्वरोगप्रशमनं सर्वपीडानिवारणम् आपदुद्धरणं वन्दे स्मतृगामी सनोवतु जन्मसंसारबन्धग्नं स्वरूपानन्ददायकं निःश्रेयसपदं वन्दे स्मतृगामी सनोवतु जयलाभयशः कामधातुर्दत्तस्य यत्स्तवं भोगमोक्षप्रदस्येमं प्रपठेत् सुकृती भवे श्रीगुरुदत्तात्रेयाय नमः दत्तात्रेयं महात्मानां वरदं भक्तवत्सलम् प्रपन्नार्तिहरं वन्दे स्मतृगामी सनोवतु दीनबन्धुं कृपा सिन्धुं सर्वकारणकारणं सर्वरक्षाकरं वन्दे स्मतृगामी सनोवतु शरणागत दीनार्तपरित्राणपरायणम् नारायणं विभुं वन्दे स्मतृगामी सनोवतु सर्वानर्दहरं देवं सर्वमङ्गलमङ्गलं सर्वक्लेशहरं वन्दे स्मतृगामी सनोवतु ब्रह्मण्यं धर्मतत्त्वग्नं भक्तिकीर्तिविवर्धनं भक्ताभीष्टप्रदं वन्दे स्मतृगामी सनोवतु शोषणं पापपङ्कस्य दीपनं ज्ञानतेजसः पापप्रशमनं वन्दे स्मतृगामी सनोवतु सर्वरोगप्रशमनं सर्वपीडानिवारणम् आपदुद्धरणं वन्दे स्मतृगामी सनोवतु जन्मसंसारबन्धग्नं स्वरूपानन्ददायकं निःश्रेयसपदं वन्दे स्मतृगामी सनोवतु जयलाभयशः कामधातुर्दत्तस्य यत्स्तवम् भोगमोक्षप्रदस्येमं प्रपठेत् सुकृती भवे श्रीगुरुदत्तात्रेयाय नमः दत्तात्रेयं महात्मानां वरदं भक्तवत्सलम् प्रपन्नार्तिहरं वन्दे स्मतृगामी सनोवतु दीनबन्धुं कृपा सिन्धुं सर्वकारणकारणं सर्वरक्षाकरं वन्दे स्मतृगामी सनोवतु शरणागत दीनार्तपरित्राणपरायणम् नारायणं विभुं वन्दे स्मतृगामी सनोवतु सर्वानर्दहरं देवं सर्वमङ्गलमङ्गलं सर्वक्लेशहरं वन्दे स्मतृगामी सनोवतु ब्रह्मण्यं धर्मतत्त्वग्नं भक्तिकीर्तिविवर्धनं भक्ताभीष्टप्रदं वन्दे स्मतृगामी सनोवतु शोषणं पापपङ्कस्य दीपनं ज्ञानतेजसः पापप्रशमनं वन्दे स्मतृगामी सनोवतु सर्वरोगप्रशमनं सर्वपीडानिवारणम् आपदुद्धरणं वन्दे स्मतृगामी सनोवतु जन्मसंसारबन्धग्नं स्वरूपानन्ददायकं निःश्रेयसपदं वन्दे स्मतृगामी सनोवतु जयलाभयशः कामधातुर्दत्तस्य यत्स्तवम् भोगमोक्षप्रदस्येमं प्रपठेत् सुकृती भवे ॐ श्रीगुरुदत्तात्रेयाय नमः दत्तात्रेयं महात्मानां वरदं भक्तवत्सलम् प्रपन्नार्तिहरं वन्दे स्मतृगामी सनोवतु दीनबन्धुं कृपा सिन्धुं सर्वकारणकारणं सर्वरक्षाकरं वन्दे स्मतृगामी सनोवतु शरणागत नारायणं विभुं वन्दे स्मतृगामी सनोवतु सर्वानर्दहरं देवं सर्वमङ्गलमङ्गलं सर्वक्लेशहरं वन्दे स्मतृगामी सनोवतु ब्रह्मण्यं धर्मतत्त्वग्नं भक्तिकीर्तिविवर्धनं भक्ताभीष्टप्रदं वन्दे स्मतृगामी सनोवतु शोषणं पापपङ्कस्य दीपनं ज्ञानतेजसः च पापप्रशमनं वन्दे स्मतृगामी सनोवतु सर्वरोगप्रशमनं सर्वपीडानिवारणम् आपदुद्धरणं वन्दे स्मतृगामी सनोवतु जन्मसंसारबन्धग्नं स्वरूपानन्ददायकं निःश्रेयसपदं वन्दे स्मतृगामी सनोवतु जयलाभयशः कामधातुर्दत्तस्य यत्स्तवम् भोगमोक्षप्रदस्येमं प्रपठेत् सुकृती भवे ॐ श्रीगुरुदत्तात्रेयाय नमः दत्तात्रेयं महात्मानां वरदं भक्तवत्सलम् प्रपन्नार्तिहरं वन्दे स्मतृगामी सनोवतु दीनबन्धुं कृपा सिन्धुं सर्वकारणकारणं सर्वरक्षाकरं वन्दे स्मतृगामी सनोवतु शरणागत नारायणं विभुं वन्दे स्मतृगामी सनोवतु सर्वानर्दहरं देवं सर्वमङ्गलमङ्गलं सर्वक्लेशहरं वन्दे स्मतृगामी सनोवतु ब्रह्मण्यं धर्मतत्त्वग्नं भक्तिकीर्तिविवर्धनं भक्ताभीष्टप्रदं वन्दे स्मतृगामी सनोवतु शोषणं पापपङ्कस्य दीपनं ज्ञानतेजसः पापप्रशमनं वन्दे स्मतृगामी सनोवतु सर्वरोगप्रशमनं सर्वपीडानिवारणम् आपदुद्धरणं वन्दे स्मतृगामी सनोवतु जन्मसंसारबन्धग्नं स्वरूपानन्ददायकं निःश्रेयसपदं वन्दे स्मतृगामी सनोवतु जयलाभयशः कामधातुर्दत्तस्य यत्स्तवम् भोगमोक्षप्रदस्येमं प्रपठेत् सुकृती भवे ॐ श्रीगुरुदत्तात्रेयाय नमः त्रेयं महात्मानां वरदं भक्तवत्सलम् प्रपन्नार्तिहरं वन्दे स्मतृगामी सनोवतु दीनबन्धुं कृपा सिन्धुं सर्वकारणकारणं सर्वरक्षाकरं वन्दे स्मतृगामी सनोवतु शरणागत नारायणं विभुं वन्दे स्मतृगामी सनोवतु सर्वानर्दहरं देवं सर्वमङ्गलमङ्गलं सर्वक्लेशहरं वन्दे स्मतृगामी सनोवतु ब्रह्मण्यं धर्मतत्त्वग्नं भक्तिकीर्तिविवर्धनं भक्ताभीष्टप्रदं वन्दे स्मतृगामी सनोवतु शोषणं पापपङ्कस्य दीपनं ज्ञानतेजसः च पापप्रशमनं वन्दे स्मतृगामी सनोवतु सर्वरोगप्रशमनं सर्वपीडानिवारणम् आपदुद्धरणं वन्दे स्मतृगामी सनोवतु जन्मसंसारबन्धग्नं स्वरूपानन्ददायकं निःश्रेयसपदं वन्दे स्मतृगामी सनोवतु जयलाभयशः कामधातुर्दत्तस्य यत्स्तवम् भोगमोक्षप्रदस्येमं प्रपठेत् सुकृती भवे ॐ श्रीगुरुदत्तात्रेयाय नमः दत्तात्रेयं महात्मानां वरदं भक्तवत्सलम् प्रपन्नार्तिहरं वन्दे स्मतृगामी सनोवतु दीनबन्धुं कृपा सिन्धुं सर्वकारणकारणं सर्वरक्षाकरं वन्दे स्मतृगामी सनोवतु शरणागत नारायणं विभुं वन्दे स्मतृगामी सनोवतु सर्वानर्दहरं देवं सर्वमङ्गलमङ्गलं सर्वक्लेशहरं वन्दे स्मतृगामी सनोवतु ब्रह्मण्यं धर्मतत्त्वग्नं भक्तिकीर्तिविवर्धनं भक्ताभीष्टप्रदं वन्दे स्मतृगामी सनोवतु शोषणं पापपङ्कस्य दीपनं ज्ञानतेजसः पापप्रशमनं वन्दे स्मतृगामी सनोवतु सर्वरोगप्रशमनं सर्वपीडानिवारणम् आपदुद्धरणं वन्दे स्मतृगामी सनोवतु जन्मसंसारबन्धग्नं स्वरूपानन्ददायकम् निःश्रेयसपदं वन्दे स्मतृगामी सनोवतु जयलाभयशः कामधातुर्दत्तस्य यत्स्तवम् भोगमोक्षप्रदस्येमं प्रपठेत् सुकृती भवे श्रीगुरुदत्तात्रेयाय नमः रदं भक्तवत्सलं प्रपन्नार्तिहरं वन्दे स्मतृगामी सनोवतु दीनबन्धुं कृपासिन्धुं सिन्धुं सर्वकारणकारणम् सर्वरक्षाकरं वन्दे स्मतृगामी सनोवतु शरणागत दीनार्तपरित्राणपरायणम् वन्दे स्मतृगामी सनोवतु सर्वानर्दहरं देवं सर्वमङ्गलमङ्गलम् सर्वक्लेशहरं वन्दे स्मतृगामी सनोवतु ब्रह्मण्यं धर्मतत्त्वग्नं भक्तिकीर्तिविवर्धनम् भक्ताभीष्टप्रदं वन्दे स्मतृगामी सनोवतु शोषणं पापपङ्कस्य दीपनं ज्ञानतेजसः च पापप्रशमनं वन्दे स्मतृगामी सनोवतु सर्वरोगप्रशमनं सर्वपीडानिवारणम् आपदुद्धरणं वन्दे स्मतृगामी सनोवतु जन्मसंसारबन्धग्नं स्वरूपानन्ददायकं निःश्रेयसपदं वन्दे स्मतृगामी सनोवतु जयलाभयशः कामधातुर्दत्तस्य यत्स्तवम् भोगमोक्षप्रदस्येमं प्रपठेत् सुकृती भवे ॐ श्रीगुरुदत्तात्रेयाय नमः दत्तात्रेयं महात्मानां वरदं भक्तवत्सलम् प्रपन्नार्तिहरं वन्दे स्मतृगामी सनोवतु दीनबन्धुं कृपा सिन्धुं सर्वकारणकारणं सर्वरक्षाकरं वन्दे स्मतृगामी सनोवतु शरणागत दीनार्तपरित्राणपरायणम् नारायणं विभुं वन्दे स्मतृगामी सनोवतु सर्वानर्दहरं देवं सर्वमङ्गलमङ्गलं सर्वक्लेशहरं वन्दे स्मतृगामी सनोवतु ब्रह्मण्यं धर्मतत्त्वग्नं भक्तिकीर्तिविवर्धनं भक्ताभीष्टप्रदं वन्दे स्मतृगामी सनोवतु शोषणं पापपङ्कस्य दीपनं ज्ञानतेजसः पापप्रशमनं वन्दे स्मतृगामी सनोवतु सर्वरोगप्रशमनं सर्वपीडानिवारणम् आपदुद्धरणं वन्दे स्मतृगामी सनोवतु जन्मसंसारबन्धग्नं स्वरूपानन्ददायकम् निःश्रेयसपदं वन्दे स्मतृगामी सनुवतु जयलाभयशः कामधातुर्दत्तस्य यत्स्तवम् भोगमोक्षप्रदस्येमं प्रपठेत् सुकृती